शेषसुत्याय नमः ओं शेषशायिने नमः ओं शिशग्नाय नमः ओं विभवे नमः ओं स्वयंभवे नमः ओं विष्णवे नमः ओं जिष्णवे नमः ओं वर्धिष्णवे नमः ओं उत्साहिष्णवे नमः ओं सहिष्णुगाय नमः ओं भ्राजिष्णवे नमः ओं ग्रहिष्णवे नमः ओं मृत्तिष्णवे नमः ओं बृहिष्णुगाय नमः ओं कालान्त्रे नमः ओं कालगोत्रे नमः ओं कालाय नमः ओं कालान्तकाय नमः ओं अखिलाय नमः ओं कालगम्याय नमः ओं कालकण्ठ वन्द्याय नमः ओं कालकालेश्वराय नमः ओं शम्भवे नमः ओं स्वयंभवे नमः अम्बोजनाभाय नमः ओं स्तम्भितवारदये नमः अम्बोदीनन्दिनी जनये नमः शोणाम्बुजप्रदाय नमः ओं कम्बुग्रीवाय नमः ओं शम्बरीरूपाय नमः ओं शम्बरेक्षजाय नमः ओं बिम्बधराय नमः ओं बिम्बरूपाय नमः ओं प्रतिबिम्बाक्रियाकृतये नमः ओं गुणावदे नमः ओं गुणागम्याय नमः ओं गुणातीताय नमः ओं गुणप्रियाय नमः ओं दुर्गुणध्वंसकृतये नमः ओं सर्वसुगुणाय नमः ओं गुणाभासकाय नमः ओं परेशाय नमः ओं परमात्मने नमः ओं परस्मै ज्योतिषे नमः ओं परागतये नमः ओं परस्मै पदाय नमः ओं वयत्वसे नमः ओं पारम्पर्यशुभप्रदाय नमः ओं ब्रह्माण्डगर्भाय नमः ओं ब्रह्मण्याय नमः ओं ब्रह्मसृजे नमः ओं ब्रह्मदोदिताय नमः ओं ब्रह्मस्तुत्याय नमः ओं ब्रह्मवादिने नमः ओं ब्रह्मचर्यपारणाय नमः ओं सत्यव्रतार्थ सन्तुष्टाय नमः ओं जशाङ्गतये नमः ओं सोमाङ्गप्राणाहरणे नमः ओं आनीताम्नाय नमः ओं मध्यसञ्चाराय नमः ओं देवासुरवरस्तुत्याय नमः ओं पदमन्मददारकाय नमः ओं धन्वन्तरये नमः ओं गच्छपाङ्गाय नमः ओं पयोनिधिविमान्थकाय नमः ओं धृतसम्मोहमयी नमः ओं हरमोहगमायने नमः रक्षोद्भञ्जनाय नमः ओं हिरण्याक्षविदारणे नमः ओं यज्ञाय नमः ओं यज्ञविभावनाय नमः ओं यज्ञयोनीर्समुद्रे नमः ओं लीलाक्रूडाय नमः ओं प्रतापपदे नमः ओं दण्डकासुर।